हरिः ओम् श्रीमन्नारायणीमु डब्बदिकटो दशकमु केसी वध यत्नेषु सर्वेष्वपि नावकेसी केसी, स भोजेषु तुरिष्टबन्धुः त्वं सिन्धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः गन्धर्वतामेष गतोऽपि रूक्षैर्नादैः समुद्वेजित सर्वलोकः भवद्विलोकावधि गोपवाटीं प्रमर्द्यपापः पुनरापतत्वां ताक्ष्यार्पिताङ्ग्रेस्तव ताक्ष एष चिक्षेपवक्षो भुवि नाम पादं भृगोः पदाघातकथां निशम्य स्वेनापि शक्यं तदितीव मोहात् प्रवञ्चयन्नस्य खुराञ्चलं द्रागमुं च च चिक्षेपितदूरदूरं स ह्यतिमूर्छितेन क्रोधोष्मणा त्वं वाहदण्डे बाहा कृतधीश्च बाहादण्डं यथास्तस्य मुखे तदानीम् तद्वृद्धिरुद्धश्वसनो गतासुः सक्ति आलम्भमात्रेण पशुः सुराणां प्रसादके नोत्न इवा कृते त्वया हर्षवसात्सुरेन्द्रास्त्वां कंसायते सौरिसुतत्वमुक्त्वा तं तद्वधोत्कं प्रतिरुध्यवाच प्राप्तेन के शिक्षपणावसाने श्रीनारदेन त्वमभिष्टुतो भूः कदापि गोपैः सह का न नान्ते निलायनक्रीडनलोलुपं त्वां मयात्मजः प्राप तमायो व्योमाभिधो व्योमचरोपरोधि सचोरपालायितवल्लवेषु चोरायितो गोपशिशून्पशूंश्च गुहासु कृत्वा पिदधे शिलाभिस्त्वया च बुद्ध्वा परिमर्दितोऽभूत् एवंविधैश्चाद्भुतकेलिभेदैरानन्द मूर्च्छामतुलां व्रजस्य पदे पदे नूतनयन्नसीमाम् పరాత్మీన్ పవనే సీ వ్యోమాసురులవధాను డబ్బది ఒకటవ దశకం సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద లక్ష్మీ నారాయణ నారాయణ గోవింద డబ్బది రెండవ దశకము అక్రూరుని ఆగమనము కంసోధనారదగిరా వ్రజవాసినం త్వాం आकर्ण्य दीर्णहृदय स हि गान्धिनेयम् आहूय कार्मुकमखच्छलतो भवन्तम् आनेतु मेननाथ सायिन् अक्रूर एष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षममनाक्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यत आनन्दभारमति भूरितरं बभार सोऽयं रथेन सुकृति भवतो निवासं गच्छन् मनोरथगणां स्वयि आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पथि किञ्चिदपि व्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयं किं वक्ष्यते स खलु मां त्वनुवीक्षितः स्यात् इत्थं निनायस भवन्मयमेव मार्गं भूयः क्रमादभिविशन् भवदङ्घ्रिपूतं बृन्दावनं हरविरिं च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरमवाप न पङ्कजाक्ष पश्यन्न वन्दत भवद्विहृतिस्थलानि त्वां सुष्ववेष्टत भवच्चरणाङ्कितेषु किं बहुजनाहि तदापि जाता एवं तु भक्तितरला विरलाः परात्मन् सायं सगोपभवनानि भवच्चरित्रगीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरितेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिमन्वयासीत् तावद् ददर्श पशुदोहविलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तम् ोमन् भवन्तमयमग्रजवन्तमन्तः ब्रह्मानुभूतिरससिन्धुमिवो द्वमन्तं सायन्तनाप्लवविशेषविविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नातिप्रपञ्चधृतभूषणचारुवेषौ मन्दस्मितार्द्रवदनौ स युवां ददर्श दूराद्रथात्समवरुह्य नमं तमेन उत्थाप्य भक्तकुलमौलिमथोपगूहन् हर्षान्मिताक्षरगिरा कुशलानुयोगी पाणिन् प्रगृह्य सबलोथ गृहं निवेथ नन्देन साकममितादरमर्चयित्वा तं यादवं तदुदितां निसमय्य वार्तां गोपेषु भूपतिनिदेशकथां निवेद्य नाना कथाभिरिहतेन निसा मनैषीः चन्द्रागृहे किमुत चन्द्रभगागृहे नु राधागृहे नु भवने किमु मैत्रविन्दे धूर्तो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशि मरुत्पुरनाथ पायाः अक्रूरिणि आगमनमु अनु डब्बदि रडव दशकं समाप्तमु ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಡಬ್ಬದೂಡ ದಶಕ ಮಧುರಗರಾತ್ರ ಪಶುಪಾಲಿಗಾಸ್ತಃ ಕಥಂ ವಿಧೀಮ समवेताः परिदेवितान्यकुर्वन् करुणानि धीरेश नन्दसूनुः कथमस्मान् विसृजे धनन्यनाथाः बतनः किमु दैवमेवमासीदिति तास्त्वद्गतमानसा विलेपुः चरमप्रहरे प्रतिष्ठमानः सः पित्रा निजमित्रमण्डलैश्च परितापभरं शमयिष्यन्वमुचः सखायमेकम् अचिरादुपयामि सन्निधिं वो भविता साधुमयैव सङ्गमश्रीः अमृताम्बुनिधौ निमज्जयिष्ये द्रुतमित्याश्वसिता वधूरकार्षीः सविषादभरं स यां च मुञ्चैरतिदूरं वनिताभिरीक्ष्यमाणः मृदु तद्दिशि पाङ्गान् सबलो क्रूरथेन निर्गतो भूः अनसा बहुलेन वल्लभानां मनसा चानुगतोऽथ वल्लभानां वनमार्तमृगं समतीतो समतीतोयमुना तटीमयासीः नियमाय निमध्यवारिणि त्वामभिवीक्ष्याधरथेऽपि गान्धिनेयः विवसो जनि किन्विदं विभोस्ते ननु चित्रं त्ववलोकनं समन्तात् पुनरेश निमद्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे हरिकम्बुगदाम्बुजैः स्फुरं तं सुरसिद्धौघपरीतमालुलोके स तदा परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोरनुवृत्त्या पुलकावृतो ययौ त्वां किमुशीतलिमा महाञ्जले यत् पुलको साविति चोदितेन तेन अतिहर्षनिरुत्तरेण सार्धम् रथवासीपवने सपाहि मां त्वं शान्ताकारं भुजगसैनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मधुरानगरयात्रानुबि मूडव दशकं समाप्तम् నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ గోవింద లక్ష్మీ నారాయణ గోవింద డెబ్బది నాలుగో దశకము మధురాపురులో శ్రీకృష్ణుని లీలా విలాసములు విగమే తత్రాంతరస్మిన్ వసన్ ఆరా మే సఖి జనైర్యాత पुरीमीक्षितुम् प्रापो राजपथं चिरश्रुतिधृतव्यालोककौतूहल स्त्रीपुंसोऽदगण्यपुण्यनिगलैराकृष्यमाणोऽनुकिं त्वत्पादद्युतिवत्स रागसुभगास्त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोधररुचो लोलाभवद्दृष्टिवत् हारिण्यस्त्वदुरस्थलीवदयिते मन्दस्मिता प्रौढिवन्नैर्मयोलसिताः कचौघरुचिवद्राजत्कलापाश्रिताः तासामाकलयन्नपाङ्गवलनैर्मोदं प्रहर्षाद्भुतव्यालोलेषु जनेषु तत्र रजकं कञ्चित् पटीं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहीति ते सद्यस्तस्य करेण शीर्षमहृथाः सोऽप्याप पुण्यां गतिं भूयो वायकमेकमायतमतिं तोषेण वेशोचितं दास्वांसं स्वपदं निनेथ सुकृतं को वेद जीवात्मनां मालाभिस्तव वा कैस्तवैरपि पुनर्माला कृतामानितो भक्तिं तेन वृतां दिदे सिथपरां लक्ष्मीं च लक्ष्मीपते कुब्जामब्जविलोचनां पथि पुनर्दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गरागमददास्तस्य महान्तं हृदि स्थामृजुतामथ प्रथयितुं गात्रेऽपि तस्या स्फुटं गृह्णन्मञ्जुकरेण तामुदनयस्तावज्जगत्सुन्दरी तावन्निश्चितवैभवास्तव वा विभो नात्यन्तपा जनाः ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकम् बृह्णानः कुसुमादि च न तदा मार्गे निबद्धाञ्जलिः नातिष्ठन् बतः यतोऽद्य विपुला मातिं व्रजामि प्रभो एेष्यामीति विमुक्तयापि भगवन्नालेपदात्र्या तया दूरात् कातरया निरीक्षत गतिस्त्वं प्राविसो गोपुरम् आघोषानुमित त्वदागम महाहर्षोल् ललद्देवकी वक्षो जप्रगलत् पयोरसमिषात् आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण नु तेजसानुपुरुषैर्दूरेण दत्तान्तरः श्रद्भिर्भूषितमर्चितं वरधनुर्मामेति वादात्पुरः प्रागृह्णा समरोपय किल समाक्रा क्षीरपि स्वः कंस पुरतः प्रारम्भतुर्योपमः चापध्वंस देवानरोमां च यत् कंसस्यापि च वेपधुस्तदुदितः कोदण्डखण्डद्वयी चण्डाभ्याहत रक्षिपूरुषरवैरुत्कूलितो भूत्वया त्वया शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकां श्रीदाम्ना सह राधिका विरहजं खेदं वदन् प्रस्वपन् आनन्दन्नवतार कार्यघटनाद् वाते स संरक्ष माम् इति श्रीकृष्णस्य मधुरापुर्यां लीलाविलास नाम चतुस्सप्ततितमस् दशकमुदीदव दशकमो कंसवध प्रातः भोज प्रस्तुते मल्लतूर्ये सङ्घे राज्ञां च मञ्चा नभिययुषि गते नन्दगोपेऽपि हर्म्यम् कंसे सौधाधिरूढे त्वमपि सह बलः सानुगश्चारुवेषो रङ्गद्वारं गतो भूः कुपितकुवलया पीडनागावलीढम् पापिष्ठापे मार्गाद्रुतमिति वचसा अम्बष्ठस्य प्रणोदादधिकजवजुषा हस्तिना गृह्यमाणः क्तोऽपि कुचकलसचिरस्पर्धिनं व्याहत्याली यथास्त्वं चरणभुवि पुनर्निर्गतो वल्गुहासि हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रं क्रीडन्नापत्य पुनरभिपततस्तस्य दन्तं सजीवं मूलादुन्मूल्य तन्मूलगमहितमहामौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभिर्ललितविरचितं राधिकायै दिशेति गृह्णानं दन्तमंसे युतमथ हलिना रङ्गमङ्गाविशन्तम् ङ्गल्याङ्गभङ्गीरभसहृतमनोलोचना वीक्ष्य लोकाः हंहो धन्योऽनुनन्दो नहि नहि पशुपालाङ्गना नो यशोद नो नो धन्ये क्षणाः स्मस्त्रिजगति वयमेवेति सर्वे शशंसुः पूर्णं ब्रह्मैव साक्षान् निरवधि परमानन्दसान्द्रप्रकाशं गोपेषु त्वं जलाशीर्ण खलु बहुजनैस्तावदा वेदितो भूः दृष्ट्वा धत्वां तदेदं प्रथममुपगते पुण्यकाले जनौखाः पूर्णानन्दाभिपाः सरसमभिजगुस्त्वत्कृतानि स्मृतानि चानूरो मल्लवीरस्तदनु नृप मुष्टिको मुष्टिशाली त्वां रामं चाभिपेदे झटिति मिथो मुष्टिपातातिरूक्षम् उत्पातापातनाकर्षण विविधरणान्यासतां तत्र चित्रं मृत्योः प्रागेव मल्लप्रभुरगमदयं भूरिसो बन्धमोक्षान् हाधिक्कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामस्त्वरितमिति जने भाषमाणे तदानीं चाणोरं तं करोत् ब्राह्मण विहलदसुं पिष्टो भून्मुष्टिकोऽपि द्रुतमथ हलिना नष्टशिष्टैर्दधावे कंसः तूर्यं खलमतिरविदन् कार्यमार्यान् पितृंस्तान् आहन्तुं व्याप्तमूर्तेस्तव च समशिषत् दूरमुत्सारणाय रुष्टो दुष्टोक्तिभिस्त्वं गरुडयिव गिरिं मञ्च मञ्चनुदं चत् खड्गव्यावल्गदुस्सङ्ग्रहमपि च हठात् सद्यो निष्पिष्टसन्धिं भुवि नरपतिमासाद्य तस्योपरिष्टात् त्वय्यापात्ये तदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः किं किं ब्रूमस्तदानीं सततमपि भिया त्वद्गतात्मा स भेजे सायुध्यं त्वद्वधोत्था परमपरवियं वासनाकालनेमेः तद्भ्रातृ नष्टपिष्ट्वा द्रुतमथ पितरौ सन्नमन्नुग्रसेनं कृत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् कामदानैः भक्तानामुत्तमं चोद्धवमरगुरोराप्तनीतिं सखायं लब्ध्वा तुष्टो नगर्यां पवनपुरपतेरुन्धि मे सर्वरोगान् ಕಂಸವಧಾನು ಡಬ್ಬದ ಐದವ ದಶಕ ಸಮ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ